हरिः ओम् श्रीगुरुभ्यो नमः। स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रसादसु वा मरुता पृशने मातरस्सु भव्यमानो विदते सोऽयग्मयः अग्ने जिह्वामनवस्सुरा चक्षसो विश्वेनो देवा अवोसागमन्मिह भद्रं कर्णे विशृणुयाम देवा भद्रं पश्ये माक्षभिर्यजत्राः तेरे रंगे स्तुष्टुवानास्तनरुभिर्वसेम देवाहे तं यदायुः शतमिन्नु शरदो अन्ते देवायतरा नश्चगराजरसं तनूनाम पुत्रासो यत्र पितरो भवन्ते मानो मध्यारे रे सताय युर्गन्तोः अदेतिर्द्योरदेतिरन्तरिक्षामदेतिर्माता स पिता स पुष्टुवानास्तनरुभिर्वसेम देवाहे तं यदायुः शतमिन्नु शरदो अन्ते देवायतरा नश्चगराजरसं तनूनाम पुत्रासो यत्र पितरो भवन्ते मानो मध्यारे रे सताय युर्गन्तोः अदेतिर्द्योरदेतिर्